ఓం నమో వెంకటేశాయ అందరికీ నమస్కారం ఈరోజు వీడియో శ్రీకాళభైరవ స్తోత్రం ఓ అథివక్తి సాయి సిద్ధగరు శ్రీరమణానందమహర్షి గురుభ్యో నమ हाविद्यादेवताभ्यो नमः ॐ श्रीदशभैरवदेवताभ्यो नमः अथ चतुर्वेदज्ञानब्रह्मसिद्धगुरुश्रीरमणानन्दमहर्षिविरचितचतुर्विंशतिश्लोकात्मक श्रीकालभैरवस्तोत्रम् ॐ शिवाय परमात्मने महाते पापनाशिने नीललोहितदेहाय भैरवाय नमो नमः ब्रह्मशिरोविखण्डिने ब्रह्मगर्वनिपातिने कालकालाय रुद्राय नमो भैरवशूलिने विष्णुमोहविनाशिने विष्णुसेवितशम्भवे विष्णुकीर्तितसोमाया कालभैरवते नमः सर्वभूषित चतुर्भुजं सुतेजसे शिवतेजोद्भवम् हरं श्रीभैरवीपतिं भजे सद्रूपं सकलेश्वरं चिद्रूपम् चिन्मयेश्वरम् तपोवन्तं महानन्दं महाभैरवते नमः नीलाय नीलकण्ठाय अनन्ताय परात्मने भीमाय दुष्टमद्दिने कालभैरवते नमः नमस्ते सर्वबीजाय नमस्ते सुखदायिने नमस्ते दुःखनाशिने भैरवाय नमो नमः सुन्दरं करुणानिधिं पावनं करुणामयम् अघोरं करुणासिन्धुं सिन्धुम् नमाम्यहम् जटाधरं त्रिलोचनं जगत्पतिम् वृषध्वजम् जगन्मूर्तिम् कपालिनीम् श्रीभैरवम् नमामितम् असिताङ्गः कपालश्च्यावुन्मत्तः क्रोधः संहारचण्डश्च अष्टभैरवते नमः कौमारी वैष्णवी चण्डी इन्द्राणी ब्राह्मणी सुधा अष्टमातृकचामुण्डा श्रीवाराही महेश्वरी काशीक्षेत्रसदास्थितं काशीक्षेत्रसुपालकम् काशीजनसमाराध्यम् नमामि कालभैरवम् अष्टभैरवसष्टारम् अष्टमातृसुपूजितम् सर्वभैरवनाथं च श्रीकालभैरवम् भजे विष्णुकीर्तितवे देशम् सर्वऋषि नमस्कृतम् पञ्चपातकनाशकं श्रीकालभैरवं भजे सम्मोहनमहारूपं चतुर्वेदप्रकीर्तितं विराट्पुरुषमहेशं श्रीकालभैरवं भजे असिताङ्गः चतुर्भुजः ब्रह्मणि मातृकापतिः श्वेतवर्णोऽहंसारूढः प्राग्दिशारक्षकः शिवः श्रीरुरुं वृषभारूढम् आग्नेयदिक्सुपालकं नीलवर्णं महाशूरं महेश्वरीपतिं भजे चण्डः कौमारी मातृकाप्रियः रक्तवर्णो महाकालः दक्षिणादिक्सुरक्षकः गरुडवाहनः क्रोधः वैष्णवी मातृका प्रभुः ईशानो नीलवर्णश्च निरुतिदिक्सुरक्षकः उन्मत्तः खड्गदारी च अश्वारूढो महोधरः श्रीवाराही मनोहरः पश्चिमदिक्सुरक्षकः कपालो हस्तिवाहनः इन्द्राणी मातृकापतिः स्वर्णवर्णो महातेजाः वायव्यदिक्सुरक्षकः भीषणः प्रेतवाहनः चामुण्डा मातृका विभुः उत्तरदिक्सुपालकः रक्तवर्णो भयङ्करः संहारः सिंहवाहनः श्रीचण्डीमातृकापतिः अश भुजः प्राक्रमीशान्यदिक्सुपालकः तन्त्रयोगीश्वरेश्वरम् तन्त्रविद्याप्रदायकम् ज्ञानदं सिद्धिदं शिवं मोक्षदं भैरवं भजे इति चतुर्वेदज्ञानब्रह्मसिद्धगुरुश्रीरमणानन्दमहर्षिविरचित चतुर्विंशतिश्लोकात्मक श्रीकालभैरवस्तोत्रं सम्पूर्णम् ॐ नमः शिवाय प्लीज सब्स्क्रैब् ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు